ॐ प्रौत्रार्हन्ति जनैर्गुण्यैर्महर्षिभिरहर्दिवन्तोऽष्टुयमानोऽप्यगुणो विभुर्विजयतेतराम् पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः नमः पाणिनिकात्यायनपतञ्जलिभ्यः शब्दविद्यासम्प्रदायकर्तृभ्यो नमर्षिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः एवञ्च अस्माकं क्रमे सप्तदशः पाठः प्रकरणसम्बद्धः आरब्धः भवति। अहम् एकवारं फलकं दर्शयामि। हा, तत्र तिङन्तसूत्राणि तिङन्तस्वरव्यवस्था किञ्चित् द्रष्टव्या अस्ति। तत्र सूत्रं भवति तिङो गोत्रादीनि कुत्सनाभीक्ष्ण्ययोः इति। अत्र तिङः इति पञ्चम्यन्तं पदं भवति। गोत्रादीनि इति प्रथमाविभक्तेः बहुवचनान्तं भवति। कुत्सनाभीक्ष्ण्ययोः इति सप्तमी विभक्तेः द्विवचनान्तं भवति। गोत्रम् आदिः येषां तानि गोत्रादीनि कुत्सनञ्च आभीक्ष्ण्यञ्च कुत्सनाभीक्ष्ण्ये तयोः कुत्सनाभीक्ष्ण्ययोः इतरेतरयोगद्वन्द्वः भवति। गोत्रादीनि इत्यत्र बहुव्रीहिः भवति। अनुदात्तं सर्वमपादादौ इति सूत्रमनुवर्तते। पदात् पदस्य इति च अधिकारद्वयमत्र भवति। अष्टमाध्यायस्य एषः प्रसङ्गः अस्ति। यद्यपि प्रधानरूपेण स्वरविषयकाणि सूत्राणि तत्र षष्ठाध्याये उक्तानि, परन्तु अष्टमे अध्याये अपि तिङन्तस्वराणां विशेषः दृश्यते। अष्टाध्याय्ये तर्हि सूत्रस्य कोऽर्थः तिङन्तात् पदात् नाम तादृशानि पदानि यानि तिङन्तानि भवन्ति। गोत्रादीनि नाम गोत्रादिगणे पठिताः ये शब्दाः सन्ति ते अथवा तानि शब्दस्वरूपाणि अनुदात्तानि भवन्ति एतयोः अर्थयोः। तदेव सर्वमपादादौ अनुदात्तं सर्वमपादादौ इत्यनुवर्तते। अतः अपादादौ स्थितं यत् पदं तस्मात् तत्र तिङन्तं पदं अ, हा, तिङन्तं यत् पदं वर्तते तस्मात् अपदादौ स्थितं यत् तिङन्तं पदं तस्मात् परतः गोत्रादिगणपठिताः शब्दाः ये सन्ति तेषां शब्दानां सर्वेपि अचः अनुदात्ताः भवन्ति। कुत्सनार्थे आभीक्ष्ण्यार्थे च गम्यमाने इति सूत्रस्य अर्थः। पचति गोत्रम् इत्यस्ति उदाहरणं प्रकृते। पचति गोत्रं नाम अत्र कुत्सार्थः अस्ति, अतः तिङन्तं पदं वर्तते अत्र पचति। अपादादिश्च वर्तते नाम कस्यचन पादस्य आरम्भे नास्ति। अतः अस्मात् परतः गोत्रशब्दः यः वर्तते गोत्रादिगण पठितः यः शब्दः अथवा यत् पदं तस्य सर्वानुदात्तता भवति। तत्र विद्यमानाः सर्वेपि स्वराः अनुदात्ताः भवन्ति इति अस्ति। कुत्सनार्थे गम्यमाने पचति पचति गोत्रम् इत्यपि अस्ति। तत्र आम् प्रकृते अपि गोत्र यः शब्दः वर्तते पचति पचति गोत्रम् अत्र पचधातुः उच्चारणार्थपरः वर्तते वेदे। गोत्रं पुनः पुनः उच्चारयति आभीक्ष्ण्यमस्ति। कुत्सनाभीक्ष्ण्ययोः कुत्सनार्थस्य तु उदाहरणं पचति गोत्रमिति दत्तम्। आभीक्ष्णे आभीक्ष्ण्यं नाम तत्र द्विः यदा प्रयोगः भवति तद् इत्युच्यते। अतः पचति पचति इति आभीक्षणम् अस्ति। अतः तदेव आभीक्षणे गम्यमाने तत्र द्वित्वमपि भवति। नित्यवीप्सयोः इत्यादीनि द्वित्वसम्बद्धानि सूत्राणि भवन्ति। ततः पूर्वं ततः परतः विद्यमानः यः गोत्रशब्दः अस्ति तिङन्तात् परतः विद्यमानः तस्य सर्वानुदात्तता भवति इति अस्य सूत्रस्य अर्थः भवति।
क्षन्तव्य उदाहरणद्वयं भवति। अग्रे कथयति एवं प्रवचन प्राहसन प्रकथन प्रत्यायनादयः नाम एतेपि ये गोत्रादिगणपठिताः शब्दाः सन्ति ते यदि तिङन्तात् परतः भवन्ति तदा कुत्सनार्थे आभीक्ष्ण्यार्थे च अर्थे गम्यमाने तत्र एतेषां पदानां गोत्रादीनां सर्वानुदात्तता भवति इति अत्र अवगन्तव्यम्। आम्, एषः अस्ति विशेषः। ततः एतावान् विषयः स्पष्टः। मम शब्दः श्रूयमाणः स्याद् वा? अस्तु, श्रूयते चेत् प्रतिस्पन्दं तत् कुर्वन्तु। कथं म्यूट् कर्तव्यं मोबैल् तः मया न ज्ञातम्, अधुना अस्तु अस्तु जातम्। अस्तु अतः अस्तु, क्षम्यताम्। आम् आम् आम्। चिन्ता नास्ति। अस्तु, अग्रे गच्छामः। ततः अग्रे कश्चन सिद्धान्तः अत्र वर्तते। कुत्सनाभीक्ष्ण्यग्रहणं पाठविशेषणम् इति। तत्र पश्यन्तु व्याख्याता किं कथयति। ननु किं कुत्सनाभीक्ष्ण्यग्रहणं गोत्रादीनां पाठविशेषणं। कुत्सनाभीक्ष्णयोः इत्युक्तं यत् तत् गोत्रादयः शब्दाः गोत्रादिगणे पठिताः सन्ति तेषां विशेषणभूतं वा भवति वा इति पृच्छ्यते। तेन कः अर्थः लभ्येत। एतयोः अर्थयोः नाम कुत्सनाभीक्ष्णयोः अर्थयोः गम्यमानयोः एतयोः अर्थयोः गोत्रादीनि यानि शब्दस्वरूपाणि भवन्ति तेषां तत्र तेषां सर्वानुदात्तता भवति। तानि च तिङः पराणि तिङः परतः यदा भवन्ति तदा अनुदात्तानि भवन्ति इति अर्थः स्वीकरणीयः। पृच्छ्यते किं तर्हि नाम एवमर्थः स्वीकरणीयः आहुस्वित् नाम अन्य अथवा अनुदात्तविशेषणं तत्र एतद् अस्ति किं कुत्सनाभीक्ष्ण्यग्रहणम् तेन तिङः पराणि गोत्रादीनि अनुदात्तानि भवन्ति एतयोः अर्थयोः गम्यमानयोः इति वा अर्थः स्वीकरणीयः। अस्मिन् विचारे तत्र निर्णयः उच्यते मूले किं कुत्सनाभीक्ष्ण्यग्रहणं पाठविशेषणार्थं नाम गोत्रादिगणशब्दाः ये पठिताः येषां पाठः कृतः वर्तते तेषामेव विशेषणत्वेन एतदर्थद्वयं स्वीक्रियते इति। तेन कुत्सनार्थकानि आभीक्षणार्थकानि च इमानि यानि गोत्रादीनि सन्ति तानि अनुदात्तानि भवन्ति इति वक्तव्यम् इति उच्यते। अयञ्च अर्थः योगविभागात् लभ्यते नाम सूत्रद्वयं क्रियते तदा अयमर्थः लभ्यते। तिङो गोत्रादीनि इत्येकः योगः क्रियते नाम एकं सूत्रं क्रियते। अनुदात्तविधानार्थः एकः योगः नाम एकं सूत्रम् एतदर्थं क्रियते। कुत्सनाभीक्ष्णयोः इति द्वितीयः योगः एवं रीत्या द्वितीयं सूत्रम् अत्र क्रियते गोत्रादीनि इत्येव परिभाषेयं नाम एषा परिभाषा भवति या अत्र उक्ता वर्तते नियमे अनियमे नियमकारिणी परिभाषा या योगविभागात् लभ्यते। इह शास्त्रे गोत्रादीनि कुत्सनाभीक्ष्ण्यविषयाण्येव ग्राह्याणि नाम अस्मिन् शास्त्रे अस्मिन् सूत्रे गोत्रादीनि यानि सन्ति तानि गोत्राभीक्ष्ण्यविषयाणि ग्राह्याणि गोत्रादिगणे पठिताः ये शब्दाः अथवा यानि शब्दस्वरूपाणि तानि तेन किं सिद्धं भवति इत्यतः तेन उपरि पश्यन्तु तेन अन्यत्रापि गोत्रादिग्रहणे कुत्सनादावेव कार्यं ज्ञेयम् इति कथयति। तर्हि अन्यत्र नाम कुत्र तद् अपि कथयति। चनचिदिव गोत्रादितद्धितां मृडिते तद्धितां मृडिते तद्धितां म्रेडिति अच्छा अत्र एवम् अस्ति मिस्प्रिण्ट् जातमस्ति। चनचिदिव गोत्रादितद्धितां आम्रेडितेष्व गते तद्धिता चनचिदिव गोत्रादितद्धितां रेडितेषु अगतेः नाम इत्यत्र यत् गोत्रशब्दः पठितः वर्तते तत्रापि एतानि गोत्रवाचकानि यानि सन्ति तानि कुत्सनभीक्षणे विषयाणि ग्राह्याणि इति एतस्य सिद्धान्तस्य ज्ञापनाय एवं योगविभागात् अयमर्थः तत्र स्वीक्रियते इति कश्चन विशिष्टः सिद्धान्तः अत्र चर्चितः वर्तते भाष्यानुरोधेन ग्रन्थकारेण। एवम् एषा काचित् चर्चा अत्र विहिता ज्ञायते। अस्तु। आम् महोदय। हा, अग्रे पृच्छति गोत्रादीनि श्रुतं हाँ जी। हाँ श्रुतं न श्रुतं महोदय, तत्र मम ध्वनिः श्रुतम्। अधुना श्रुतः श्रुतः श्रुतः
ध्वनिः श्रुतः। ततः गोत्रादीनि किम्? नाम गोत्रादीनि किमर्थमुच्यन्ते इति चेत् तत् पश्यन्तु। पचति पापं, पापम् इति शब्दः अथवा एतत् पदं गोत्रादिगणे नास्ति। अतः प्रकृतसूत्रेण उच्यते या सर्वानुदात्तता उत्तरपदस्य सा न भवति इति भावः। कुत्सेति किं नाम कुत्सार्थे गम्यमाने भवति। खनति गोत्रं, गोत्रशब्दः गोत्रादिगणपठितः परतः अस्ति तिङन्तात्, तथापि सर्वानुदात्तता अस्य न भवति। कुतः? कुत्सार्थः अत्र नास्ति। हम्म? इत्यस्ति विषयः। समेत्य कूपम् इति नाम प्रकृते आभीक्ष्ण्यार्थः वा कुत्सार्थः नास्ति इति कारणात् प्रकृते अपि तत्र कूप शब्दः सर्वानुदात्ततां न प्राप्नोति इति। कुत्सेति किमिति एतस्य प्रत्युदाहरणस्य अथवा प्रश्नस्य एतस्य प्रश्नस्य प्रत्युदाहरणरूपेण उदाहरणद्वयम् अत्र दत्तं। खनति गोत्रं समेत्य कूपम् इति भावः। सम्यक्। एतद् तर्हि एकं जातं। द्वितीयं किमस्ति भवत्याः सूच्यां सूत्रं? तिङ् इत्तत् किं कथयति तत् पश्यामः। आं महोदय सम्यक्। हम्म, तत्र तिङ् किं कथयति? तिङ् अतिङः एवं विग्रहः भवति। न तिङ् अतिङ्। तस्मात् अतिङः इत्यत्र नञ् समासः। अत्र ङकारद्वयं तु ङमुडागमवशात् लभ्यते। ह्रस्वादजिगमननित्यमिति कारणात्, अन्यथा तिङ् अतिङ्, तिङ् अतिङः एवं रीत्या पदद्वयम् अत्र अस्ति। प्रकृते अनुदात्तं सर्वमपादादौ पदात् पदस्य इति अधिकारः अनुवर्तन्ते। सूत्रस्य अर्थः भवति अतिङन्तात् पदात् परं तिङन्तं निहन्यते। नाम अतिङन्तं यत् पदमस्ति तस्मात् अतिङन्तात् पदात् परतः तिङन्तं यदि पदं भवति तर्हि तस्य तिङन्तस्य सर्वानुदात्तता भवति इति सूत्रस्य अर्थः। अग्निमीळे इति प्रसिद्धम् उदाहरणं वर्तते। प्रथमः न ईकारः स्वरितः तु उदात्तादनुदात्तस्य स्वरितः इति कारणात् श्रूयते, अन्यथा सर्वानुदात्तता अत्र भवति। सम्यक्। अग्रे पश्यामः किं सूत्रमस्ति। आं महोदय सम्यक् अस्ति। सम्यक्, उत्तमम्। तत् क्षम्यताम्, एकं क्षणं भवति मम कृते अन्म्यूट् कर्तुं मातः तत्र चिन्ता नास्ति, एकं चिन्ता क्षणं। चिन्ता नास्ति। तत्र किञ्चित् भवितुमर्हति, नेट्वर्क् कारणादपि भवितुमर्हति। अग्रिमं सूत्रमस्ति भवत्याः क्रमे अङ्गाप्रातिलोम्ये। तत् पश्यामः। एतत् जातमेव जातम्। अग्रे इतोपि अग्रे अस्ति, प्रायः अत्र अस्ति। अङ्गाप्रातिलोम्ये इति किं कथयति? हा, तत्र सूत्रे अङ्ग इति एकं पदं वर्तते। अव्ययम् अस्ति एतत्। अङ्ग इति अव्ययमपि भवति। अप्रातिलोम्ये इति सप्तम्यन्तं पदं भवति। प्रतिलोम्नः बहवः प्रातिलोम्यं, न प्रातिलोम्यम् अप्रातिलोम्यं, तस्मिन् अप्रातिलोम्ये एवं नै तत्पुरुषसमासः अत्र भवति। तिङ् न तिङ् इति अनुवर्तते, नाम अतिङ् इत्यनुवर्तते। अनुदात्तं सर्वपादादौ इति पदात् पदस्य इति च अनुवर्तते। तर्हि सूत्रस्य कः अर्थः? अङ्ग इत्यनेन युक्तं, नाम अङ्ग इति शब्देन युक्तं यत् तिङन्तं तत् न अनुदात्तं, तस्य अनुदात्तता अत्र न भवति। तिङन्तिङः इत्यनेन प्राप्तायाः अनुदात्ततायाः एषः निषेधः भवति इति चिन्तयामि। उदाहरणमस्ति अङ्गकुरु, अङ्गकुरु, अङ्गकुरु। तर्हि प्रकृते अङ्ग इति शब्देन योगः अपि कृतः वर्तते। ततः परतः तिङन्तं पदं कुरु इति अस्ति। अतः तिङः इत्यनेन सर्वानुदात्ततायाः निषेधः, सर्वानुदात्तता प्राप्ता भवति कुरु इत्येतस्य, तस्याः निषेधः अङ्गाप्रातिलोम्य इत्यनेन
क्रियते तर्हि अप्रातिलोम्ये अर्थे गम्यमाने अप्रातिलोम्यं नाम आनुकूल्यम् इत्यर्थः प्रतिकूलतायाः विपरीतं किम् आनुकूल्यम् इति भावः तर्हि प्रत्युदाहरणं प्रस्तौति अप्रातिलोम्य किम् अङ्गकूजसि वृषला अत्र आ, अप्रातिलोम्यं नास्ति प्रातिलोम्यम् अस्ति अतः एषः निषेधः अपि न प्रवर्तते फलतः सर्वानुदात्तता भवति इति भावः एतत् तस्यैव भागः अस्ति अङ्गकूजसि वृषला इदानीं ज्ञास्यसि जाल्मा इति हम्म। अनभिप्रेतम् असौ कुर्वन् प्रतिलोमो भवति नाम यः अभिप्रेतः नास्ति यस्य अभिप्रायः नेष्टः तादृशम् अनभिप्रेतं प्रति असौ कुर्वन् प्रतिलोमः भवति नाम एवं वदन् अथवा एवं कूजनक्रियां कुर्वन् एषः प्रतिलोमः भवति नाम अनुकूलो न भवति अतः अप्रातिलोम्याभावे प्रकृते एषः निषेधः अपि न प्रवर्तते इति भावः सम्यक् मन्यः ततः अग्रिमं आं हा, महोदय धन्यवादः सम्यक्। धन्यवादः अग्रिमं सूत्रमस्ति हिच हिच इति सूत्रं हा, समीपे एव अस्ति किं वदति पश्यामः हि इति अव्ययं भवति प्रसिद्धं भवति च इत्यपि अव्ययं भवति प्रसिद्धं भवति पदद्वयमपि अव्ययमस्ति ततः अप्रातिलोम्ये इत्यनुवर्तते न तिङ् अनुदात्तं सर्वपादादौ अनुदात्तं सर्वपादादौ पदात् पदस्य एते अधिकाराः अत्र सम्बद्धाः भवन्ति ततः सूत्रार्थः उच्यते हि युक्तं तिङन्तं नानुदात्तं नाम तादृशं तिङन्तं येन तिङन्तेन सह तत्र केनचन हि इत्यनेन हि इति अव्ययेन यदा योगः कृतः भवति तदा तिङन्तम् अनुदात्तं न भवति तिङ् इत्यनेन प्राप्ता सर्वानुदात्तता न भवति इति आहिष्मा याति इति तर्हि अत्र वाक्ये हि इत्यस्य प्रयोगः वर्तते अतः याति इति एतस्य सर्वानुदात्तता न भवति तस्याः प्रकृतसूत्रेण हि च इत्यनेन निषेधो भवति इति भावः एवमेव उदाहरणान्तरमस्ति आहि रुहतं रुहधातुः रुहन्तं रुहन्तम् इति अस्ति क्वचित् रुहतम् इत्यपि पाठः दृश्यते रुहधातोः क्रियापदमेतत् अत्र तदेव प्रकृते अपि हि इति योगकारणेन प्रकृतसूत्रं यदस्ति तेन निषेधः भवति इति अस्ति अत्रापि विशेषः तिङ् इति व्यवस्थायाः निषेधः भवति इति स्पष्टं मान्याः छन्दस्यनेकमपि साकाङ्क्षम् एवं मान्यः अग्रिमं सूत्रमस्ति छन्दस्यनेकमपि साकाङ्क्षम् इत्यस्ति तर्हि छन्दसि सप्तम्यन्तम् अनेकं प्रथमान्तम् अपि अव्ययं साकाङ्क्षम् इति अपि अव्ययम् न एकम् अनेकं न तत्पुरुषः सः आकाङ्क्षया साकाङ्क्षं सः आकाङ्क्षया वर्तते यत्किमपि तत् साकाङ्क्षं भवति बहुव्रीहिः अत्र अस्ति हि न तिङ् अनुदात्तं सर्वम् अपादादौ पदात् पदस्य एते च सर्वेपि अनुवर्तन्ते सूत्रार्थं पश्यन्तु हि इत्यनेन युक्तं साकाङ्क्षम् अनेकमपि नानुदात्तम् इति न तद् तदेव पदात् परतः अस्ति चेदपि हि शब्देन युक्तं यत् अनेकं तिङन्तम् अस्ति तस्य अपि सर्वानुदात्तता न भवति छन्दसि वेदे इति वः तर्हि अत्र पश्यन्तु किमुच्यते अनृतं हि मत्तो वदति पाप्मा चैनं युनाति तिङन्तद्वयमपि न विहन्यते प्रकृते अमृतं हि मत्तो वदति इत्यत्र वदति इति तिङन्तं पाप्मा चैनं युनाति इति तत्र द्वितीयं च यत् तिङन्तं वर्तते हि इति योगकारणात् द्वयमपि न निहन्यते नाम द्वयोरपि तत्र प्राप्ता भवति या अनुदात्तता सा प्रकृतसूत्रेण छन्दस्यनेकं साकाङ्क्षम् इत्यनेन निषिध्यते निषेधो भवति इति भावः सम्यक् मान्यः आं महोदय सम्यक्। ततः अग्रे अस्ति एतत् सूत्रमत्र वारद्वयं लिखितम् अभूत् परन्तु एतत् सूत्रम् एकमेव अस्ति द्वयं नास्ति अतः पठामः
उपसर्गव्यपेतञ्च इत्यस्ति। यावद्यथाभ्याम् इति सूत्रात् यावद्यथाभ्याम् इति अनुवर्तते। पूजायां नानन्तरम् इति सूत्रात् इति सूत्रं समग्रमपि अनुवर्तते। तिङ् न अनुदात्तं सर्वम् अपादादौ पदार्थपदस्य इति अधिकाराः च अत्र अनुवर्तन्ते। कुत्र? अत्र उपसर्गव्यपेतञ्च इत्यत्र। हा, उपसर्गेण व्यपेतम् उपसर्गव्यपेतम्। व्यपेतं नाम तत्र व्यवहितम्। उपसर्गेण व्यवहितं च। तर्हि सूत्रस्य कोऽर्थः इति चेत् पूर्वेण अनन्तरम् इत्युक्तम्। पूजायान्नानन्तरम् इत्यनेन इति भावः। उपसर्गव्यवधानार्थं वचनम् नाम तत्र गतसूत्रयोः यावद्यथाभ्याम् इत्यस्य पूजायाम् नानन्तरम् इत्यस्य च बोधः परमे एतस्य सूत्रस्य अवगमनं भवति। अतः सूत्रार्थः कः भवति? यावत् इति यः शब्दः अस्ति, यावद्यथाभ्याम् इत्यत्र चर्चितः खलु, अपि च यथा शब्दः यः अस्ति, यावत् शब्देन यथा शब्देन युक्तम्, अपि च उपसर्गेण व्यवहितं। हम्म? किन्तु अनन्तरं यत् तिङन्तं नाम अव्यवहितं यत् तिङन्तं तस्य अनुदात्तता न भवति। तस्य अननुदात्तता न भवति नाम अनुदात्तता एव भवति अन्ततः। पूजायाः विषये गम्यमाने सम्माननार्थे गम्यमाने पूजायाम् इति उच्यते। अतः तत्र उदाहरणम् उच्यते। किम् उदाहरणम् उच्यते? यावत् पचति शोभनम् इति अस्ति। तर्हि प्रकृते यावत् इत्यनेन योगः कृतः अस्ति प्रपचति। अत्र यावत् प्रपचति इत्यनयोः मध्ये प्र इति उपसर्गेण व्यवधानं कृतं वर्तते। तथापि तिङतिङः इत्यनेन सर्वानुदात्तताया प्राप्ता भवति, तस्याः यावद्यथाभ्याम् इत्यनेन निषेधः भवति, परन्तु पूजायामनानन्तरम् इत्यस्य न प्रवृत्तिः भवति। अपि तु अन्ततः उपसर्गव्यपेतम् इत्यनेन अन्ततः प्रकृते नाम प्रतिप्रसवः क्रियते अनुदात्ततायाः। एतदर्थम् एतत् सूत्रं वर्तते इति अस्ति। अपि च ततः किम् उक्तं नाम यावत् एतदनन्तरम् उपसर्गः भवेत् तदनन्तरं पचति भवेत्। एतेषां मध्ये अन्यः कोऽपि न भवेत्। तदर्थम् अनन्तरम् इत्येव इति कथयति। अतः तदर्थम् अपि उदाहरति। यावत् देवदत्तः प्रपचति, तर्हि पश्यन्तु यावत् प्रपचति इत्यनयोः मध्ये देवदत्तः इत्यनेन व्यवधानम् अस्ति। अतः प्रकृतसूत्रं यद् वर्तते किं तत् उपसर्गव्यपेतं च तदत्र न सम्बध्यते इति भावः। यतः प्र इत्यस्य व्यवधानमेव तत्र शक्यते। अन्यविधं यदि यावत् एतस्य पचति एतस्य च मध्ये अस्ति उपसर्ग भिन्नं यदि पदं तदा तु अत्र कार्यं न भविष्यति इति भावः। एवमस्ति विशेषः। अवगम्यते? आम् महोदय अवगम्यते। सम्यक्। अग्रे अस्ति शेषे विभाषा। एकक्षणं, पञ्चनिमेषाः सन्ति खलु? अस्तु, एकं सूत्रद्वयं वा पश्यामः। शेषे विभाषा एतत् सूत्रमपि अत्रैव आसीत् खलु? एतदस्ति खलु अत्र। शेषे इति सप्तम्यन्तं विभाषा इति प्रथमान्तम्। अहो तिङ् न अनुदात्तं सर्वमपदादौ अपादादौ पदात् पदस्य एतत् सर्वम् अत्र अनुवर्तते। ततः सूत्रस्य अर्थः भवति अहो इत्यनेन युक्तं यत् तिङन्तम्। अहो इति एकः निपातः वर्तते, अर्थात् अव्ययं भवति। एतेन युक्तं यत् तिङन्तं वा अनुदात्तं पूजायां विकल्पेन अनुदात्ततां भजते। पूजार्थे गम्यमाने अहो कटं करिष्यति सम्माननार्थः अत्र वर्तते। तर्हि अहो कटं करिष्यति, करिष्यति इत्यत्र विकल्पेन अनुदात्तता भवति। अन्यासुरव्यवस्था यथा यथमत्र प्रवर्तते इति भावः। ज्ञायते? आम् महोदय ज्ञायते। अग्रिमम् अस्ति लोपे विभाषा इत्यस्ति। एतत् सूत्रं लोपे लोपे विभाषा। हा,
अग्रे अस्ति तो द्वापञ्चाशं सूत्रम् अत्र अस्ति। लोपे सप्तमेन्दविभाषा प्रथमान्तम्। किं क्रियाप्रश्नेन सर्वं उपसर्गं कट् भवति? जातमस्ति किमपि तत्र मया न दृश्यमानमस्ति वा श्रूयमाणमस्ति। एवं वा? अधुना श्रीप्रिया महोदय भवत्या दृश्यते श्रूयते? अधुना एव अस्ति। आगतम्? हा अधुना एव। अस्तु अस्तु अस्तु। तर्हि लोपे विभाषा इति एकं पठामः। लोपे इति सप्तम्यन्तं विभाषा इति प्रथमान्तं कोऽर्थः? किमः आम् आगतम्। अप्रयोगे उक्तं वा? नाम तत्र किं क्रियाप्रश्ने अनुपसर्गम् अप्रतिषिद्धम् इत्यनुवर्तते, तिङ् न अनुदात्तं सर्वम् अपादादौ पदात् पदस्य एताः अनुवृत्तयः अत्र भवन्ति। तर्हि क्रियायाः प्रश्नार्थे विद्यमानः यः किं शब्दः तस्य लोपः अर्थात् अप्रयोगः यदा भवति तदा उपसर्गरहितः उपसर्गरहितम् अपि च अप्रतिषिद्धं यत् नाम प्रतिषेधरहितं यत् तिङन्तं पदं वर्तते तस्य विकल्पेन सर्वानुदात्तता न भवति इति भावः। नाम विकल्पेन सर्वानुदात्तता भवति इति इत्येव अन्ततः अर्थः लभ्यते। तर्हि उदाहरणमस्ति देवदत्तः पचति आहोस्वित् पठति। तर्हि प्रकृते किम् इत्यस्य शब्दस्य प्रयोगः अपि नास्ति, अन्यानि सर्वाणि निमित्तानि सर्वाणि अपि वर्तन्ते। तिङन्तिङः इत्यनेन प्राप्ता या सर्वानुदात्तता तस्याः विकल्पेन लोपे विभाषा इत्यनेन निषेधः क्रियते। अतः नाम सा सर्वानुदात्तता एकस्मिन् पक्षे प्रवर्तते पठति इति तिङन्तस्य, अपरस्मिन् पक्षे न प्रवर्तते इति भावः। इति लोपे विभाषा इति सूत्रस्थः विशेषः। स्पष्टं वा महोदयः? आम् महोदय। सम्यक्। तर्हि अन्यत् अग्रिमकक्षायां द्रक्ष्यामः। मङ्गलं कुर्मः। श्रौत्रार्हन्ति च नैर्मह्यर्षिभिर्हरदिवन्तोष्टुयमानोऽप्यगुणो बिभ्रविजयते तराम् पूर्वार्धे कथितास्तुतिपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य स्वरप्रकरणविषयकः एषः सप्तदशः पाठः अस्माकं क्रमे प्रवृत्तः। अग्रिमकक्षायाम् अग्रिमाणि सूत्राणि आदाय पुनः मिलामः। सर्वेभ्यः नमस्कारः मान्यः। नमो नमः।